एक नदी असते. नद्याः नाम सरस्वती अस्ति. सरस्वत्याः वामतः दक्षिणतः च वृक्षाः सन्ति. एक पुरुष अस्ति. पुरुषस्य नाम परशुराम अस्ति. सः धनप्राप्तुं वृक्षकर्तनं करोति. प्रभातकाले वृक्षकर्तनं करोति स्म. हस्ततः परशु नद्यां पतति. सः नद्यां पश्यति. परशु नास्ति. सः परशुं न पश्यति. सः दुःखम् अनुभवति. ॐ नमः शिवाय जपति. सः शिवभक्तः अस्ति. शिव प्रकटति. पृच्छति, भोः परशुराम, वत्स, भवान् किं दुःखम् अनुभवति? हे प्रभो, मम एकमेव परशु नद्यां पतति. शिव नद्यां गत्वा ताम्रपरशुम् आनीत्वा पृच्छति, एषः परशु भवतः वा? परशुराम उत्तरं ददाति, न, सः परशु मम नास्ति. शिव पुनः गच्छति. गत्वा किम् आनयति? रजतं परशु आनयति. पृच्छति, एषः परशु भवतः वा? परशुराम पुनः उत्तरति, न, सः परशु मम नास्ति. शिव पुनः गच्छति. सुवर्णं परशु आनयति. परशुरामः पृच्छति, एषः परशु भवतः वा? परशुराम उत्तरं वदति, न, सः परशु मम नास्ति. शिव पुनः नद्यां गच्छति. परशुरामस्य परशुं ददाति. परशुरामः आनन्दम् अनुभवति. धन्यवादः वदति. परशुराम सुवर्णं रजतं ताम्रं च परशु उपायनं रूपेण प्राप्तवान्. परशुराम पुनः कार्यारम्भं करोति. परशुरामस्य पत्न्याः नाम किम् अस्ति? पत्न्याः नाम परशु सीता अस्ति. सा पाककला न जानाति. तथापि गृहतः भोजनम् आनयति. भोजनम् अति कटुः अस्ति. परशुराम शीघ्रं जलम् इच्छति. परशु सीता जलम् आनीतुं नदीं गच्छति. स्वयं जलं पिबति. मुखं प्रक्षालयति. केश करिष्यति. शृङ्गार करिष्यति. शाटिका धारयति. उत्थाय सन्तोलनं न भवति. नदीं पतति. नद्यां पतति. परशुरामः पत्न्या अन्वेषणं करोति. अत्र करोति, तत्र करोति, सर्वत्र करोति. पत्न्याः न पश्यति. न दृष्ट्वा अति रोमहर्ष अनुभवति. हर्षम् अनुभूत्वा वदति, ॐ नमः शिवाय. शिव पुनः प्रकटति. यदा प्रभु कारणं पृच्छति तदा परशुरामः वदति, यद्यपि मम पत्नी नद्यां पतति, तथापि हे प्रभो, चिन्ता नास्ति. कृपया मम पत्नी मम कृते न ददातु. परन्तु प्रभु वदति, मम भक्त न सुख च न दुःख च अनुभवति. स्थितप्रज्ञ अस्ति. प्रभु नद्यां गच्छति. परशुराम इतोपि अधिकतम आनन्दम् अनुभवति. यतः सः ऐश्वर्यां, कत्रीणां, प्रियङ्कां स्मरति. प्रभु नदीं गत्वा किम् आनयति? परशु सीता आनयति. परशुराम खेदपूर्वक पृच्छति, हे प्रभो, भवतः सुवर्णकं रजतं ताम्रं परशुं दत्तवान्, किन्तु मम पत्न्या सह ऐश्वर्यां, कत्रीणां, प्रियङ्कां किमर्थं न ददाति? भगवान् वदति, मम भक्त मम अति प्रिय अस्ति. एकपत्नी
अस्ति चेत् अपि कष्टः भवति। यदि चतस्रः पत्नी सन्ति तर्हि महा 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 कष्टः अनुभवति। नमो नमः। कथमस्ति भोः? सम्यक् अस्ति भोः। कथमस्ति भोः? सम्यक् अस्ति भोः। इदानीम् एकमपि कथा जयन्त महोदय। एकदा सुन्दरे नगरे एकः ससः कूर्मः च अस्ति। एकं दिने ससः कूर्मः च स्पर्धं करणीयम् इति चिन्तनं करोति। ते स्पर्धाम् अभ्यासं करोति। स्पर्धा आरम्भितवान् ससः गुडु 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 शीघ्रं शीघ्रं धावति। कूर्मः मन्दं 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 चलति। किञ्चित् समयानन्तरं ससः पश्यति, नास्ति। ससः चिन्तयति, अहं किञ्चित् समयं विश्रान्तिं करोमि। ससः निद्रितवान्। तदा उत्तिष्ठवा अत्र तत्र सर्वेत्र पश्यति, कूर्मः अपि नास्ति। ससः पुनः धावति, गुडु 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 गुडु। तत्र गत्वा पश्यति, कूर्मः पूर्वेव आगतवान्। ससः बहु दुःखं प्राप्तवान्। Moral: slow and steady wins the race. द्वितीय भाग। ससः कूर्मे च महाविद्यालय प्रवेशत्वां गतवन्तः। ससः अंख्या 90% अस्ति। कूर्मः प्रतिष्ठा केवलं 60 अस्ति। कूर्मस्य प्रवेशः भवति, ससहस्य प्रवेशः न भवति। किमर्थम्? एषा महाविद्यालय संस्कृत महाविद्यालय अस्ति। ससः संस्कृतं न जानाति। धन्यवादः।